अथ श्रीभूतनाथगीतासु सप्तमोऽध्यायः। राजोवाच लीने ब्रह्मणि चित्ते तु व्यर्थं कथम् ईश्वर करोति कर्मवैराग्यं केन सम्भवति प्रभो मत्संशयविनाशार्थं वद वारिजलोचन। श्रीभगवान् उवाच क्रीडासक्तो नरः कश्चित् आरुह्यात्युन्नतं ध्वजम् तस्मिन्निवेश्य चित्तं तु क्रीडां सम्यक् करोत्यहो तद्वद्ब्रह्मणि चित्ते तु लीनेऽपि नृपसत्तम नास्ति दुष्करता वृत्तेः कर्मणः कल्यमानस। जनकः श्रीशुको गार्गी खड्वाङ्गस्तापसोत्तमाः एते वसन्नपि भुवि राजन् सांसारिका इव अभवन्मोक्षपदवीं प्राप्तः सत्यं मयेरितं दृश्यवस्तुनि सर्वाणि ह्यस्थिराणि महामते सुस्थिरः परमानन्दः केवलं धरणीपते। अयः पाषाणकाष्ठाश्च नश्यन्ति क्रमशो नृप अस्थित्वं मांसरक्तैश्चैर्मलमूत्रान् अन्वितैर्युतं कळेबरं कथं राजन् सुस्थिरत्वेन तिष्ठति मायाविकारमत्यन्तम् अद्भुतं किमतः परं। जातमात्रः शिशुर्धेनोः स्तन्यं पातुं धरापते उत्थाय चुञ्चुकं तस्या परामष्टि तत्क्षणं तत्रास्ति दुग्धमित्येवं को वदत्तं शिशुं प्रति मायायाश्च विकारं च पुनः किं प्रवदाम्यहम्। भर्तृशुश्रूषया हीनां स्वभार्यामपि भूपते भर्ता न स्निह्यत्यदृढं परमार्थं विचारय विना कार्यं महाराज नान्यं स्निह्यति कोऽप्यहो। सञ्चिन्त्य वस्तुनिस्सारं दुस्सहं दुःखमुप्यहो वृथा वहसि भूपाल किमर्थं वद साम्प्रतं योषित्कटाक्षजालेऽस्मिन् पतितो यस्तु मानवः सुखं तस्य भवेत् क्वापि न कदापि धरातले। पुमान् वृणीयात् सन्तत्यै चार्वीमेकां मनस्विनीं तद्विनान्यङ्गनामोहम् उत्तमानाम साम्प्रतं। रङ्गं विश्वमिदं विद्धि नेपथ्येशो जगत्पतिः यामिनी स्याद्यवनिका दीपः साक्षाद्दिनेश्वरः नटा भवन्ति जीवाश्च राजर्षे त्वं विचारय कर्मवाद्यं तु भवत्यत्र वासना गानमप्यहो एवं तु नाटकक्रीडां कुर्वन्ति मनुजा भुवि एवमादीनि कार्याणि चिन्तितानि यदि प्रभो वैराग्यं भवति क्षिप्रं मानुषस्य सुदुर्लभम्। इति श्रीब्रह्माण्डपुराणे श्रीभूतनाथ उपाख्याने श्रीभूतनाथगीतासु कर्माकर्मयोगो नाम सप्तमोऽध्यायः। अथ श्रीभूतनाथगीतासु अष्टमोऽध्यायः। राजोवाच वर्णाश्रमाणां धर्मञ्च वद त्वं जगतां पते। सूत उवाच तच्छ्रुत्वा मन्दहासोऽद्यन्मुखपद्मो वदत्प्रभुः। श्रीभगवानुवाच एकवर्णमिदं पूर्वं विद्धि विश्वं महामते नानात्वात् कर्मणां भूयः चातुर्वर्ण्यं प्रतिष्ठितं विप्रक्षत्रियवैश्याश्च शूद्राश्चेति चतुर्विधाः मुखबाहुरुपादाश्च मम पार्थिवसत्तम चातुर्वर्ण्यमिदं प्रोक्तं कर्मणा समजायत। विप्रस्तु सात्विको राजन् रजःसत्त्वयुतो नृप गुणत्रयसमावेश्य शूद्रो राजसतामसः लक्षणं तृणस्याथ मयोक्तं पूर्वमेव हि। चत्वारो ह्याश्रमाः प्रोक्ताः तेषां गार्हस्थ्यमुत्तमं वानप्रस्थो ब्रह्मचारी मस्करीन्द्रश्च सादरं मध्याह्ने क्षुन्निवृत्त्यर्थं गृहस्थं संस्तुवन्त्यहो बहवो जीवजालाश्च गृहस्थात् उपजीवनं नित्यं कुर्वन्त्यहो राजन् तस्मात् श्रेष्ठस्तदाश्रमः। चेतो नित्यं घटयितुं साक्षात् ब्रह्मणि निर्मले किमर्थमेतज्ज्ञानं त्वं वेत्तुमिच्छसि मानसे।
तत्त्वशास्त्रेण बहुना मनीषा भ्रमणं फलम् अतोऽहं त्वां ब्रवीम्यद्य तत्त्वानां सारमीदृशम् सत्कर्महीने चित्तेऽस्मिन् निर्ममत्वं न चेच्छसि तस्माद् वेशयितुं साक्षात् परब्रह्मणि निर्मले मानसं मानवाधीश न शक्तो भवसि ध्रुवम् असस्य क्षेत्रसदृशं तव चित्तं भविष्यति क्षेत्रं च सस्यरहितं बहुकण्डकैश्च शष्पैः प्रदुष्यति च काननवल्लिकाभिः निष्कर्मिणश्च हृदयं बदमूढकार्यात् तद्वच्छ दुष्यति निबोधज सत्यमेतत् सर्वज्ञोऽहं सर्वगोऽहं सर्वसाक्ष्यहमेव भो सर्वधर्मान् परित्यज्य सदा मां मनसा भज अहं त्वां सर्वदुःखेभ्यो मोचयित्वातिवेगतः कैवल्यपदवीं तुभ्यं दास्यामि नृपसाम्प्रतम् इति श्रीब्रह्माण्डपुराणे श्रीभूतनाथ उपाख्याने श्रीभूतनाथगीतासु वर्णविभागयोगो नाम अष्टमोऽध्यायः समाप्तः इति समाप्ता श्रीभूतनाथगीता। ॐ शान्तिः शान्तिः शान्तिः।